शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुक्तान्तं तपोनिधिम्। ॐ नमो भगवते वासुदेवाय। विश्वं विष्णुर्वषट्कारो भूतभव्यभव्यप्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्व शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्ट स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिकधाम पवित्रं मङ्गलं परम् ईशान राणदः राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः प्रमः अनुत्तमो दुराधर्ष कृतज्ञप्रीतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभव अह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युतः
वृषा कपिर्मे आत्मा सर्वयोगविनिश्रितः वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्राशुर्मोघः शुचिरूर्जितः अतीन्द्रसङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमानमेयात्मा महादृधृत् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधिः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरण सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतसम्भ्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः प्रसाद प्रसन्नात्मा विश्वधिग्विश्वभुक् विभुः सद्भरता सन्तकल् साधुर्जघनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्धसङ्कल्पः सिद्धिद सिद्धिसाधनः विशाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानो
श्रुतिसागरः सुभुजो दुर्धरो वाग्मिमहेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप क्षिपिविष्ट प्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मा प्रतापनः रिक्तः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतसेतुं सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कान्त कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृष क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्मध्यः उच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानं प्रमत्तः प्रतिष्ठितः स्कन्दधराधुव्या वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलशतावर्तद् पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मभवशरीरः महर्धिरित्थो वृद्धात्मा महाक्षो गरुडध्वज अतुल शरभो भीमः समयज्ञो हविहरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयति विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशनः भवः शोभनो देव श्रीगर्भ परमेश्वरः कर्णं कारणं कर्ता बकहितो दहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धी परमस्पष्ट तुष्टपुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः
कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाघमः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रीक्षमक्षामः समीहनः यज्ञो महेजश्च क्रतुसत्रन् सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तरम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्धो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्राक्षर विवेकाकृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरु उत्तरो गोपतिर्गोपा राजनम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुसत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधीशयोक्तकः असो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाश्रुमाः कृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वृथा स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो विक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिः सत्तमः सुधन्वा खण्डपरशुरपारुणो द्रविणप्रद दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः दिशामासामगः सावनिरभारं देशदं दिशन् सिन्यासपृच्छवशाम्भो विश्वासन्ति परायन् शुभङ्गशान्तिदः सष्टाकुमुद फलेष्वयः गोहितो गोपतिर्गोप्तवशघोक्षो
वृषप्रियः पनिवारति निवृत्तात्मा सर्षेपत्पक्षेमकृच्छिवः शेरत्सवक्षा श्रीवासः शेपतः श्रीनपामनः शीश श्रीनिवास श्रीदिः श्रीनिपावनः श्रीश श्रीनिवासः श्रीनिधि श्रीवीर्भावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्ण सर्वतश्चक्षुर्निश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौर्यशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिः हरिः कामदेव कामपालः कामिकान्त कृतागमा अनिर्देशव पुर्विष्णुर्विरोनन्तो धनञ्जया ब्रह्मण्यो ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मत्योऽङ्कहनप्रियः महाग्रमो महाकर्मा महातेजा महोरभः महाप्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोतं स्तुतिस्तोतारणप्रियः पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुना भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुद्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिः
मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकस्तवतः किं यत्तत् पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषो द्युतिधर सर्वशस्त्रभृतावरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावश् चतुर्वेदवेदेकपातु समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमा उद्भव सुन्दर सुन्दोरत्ननाभः सुलोचनहर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः अमुर वन्दय कुन्दपर्जन्य पावनो निलः अमृताशोऽमृतवपः सर्वज्ञः सर्वतोमुखः सुलभः सुवरतसिद्धः शत्रुजिच्चित्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चानुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्व सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुन्द्रन्निर्गुणो महा अधृतस्वभृतस्वास्य प्राग्वंशो वंशवर्धनः भारभत् कथितो योगी योगीशः सर्वकामदः आश्रम श्रमणः क्षामसुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायः प्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत भुक्तिभू रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठानबद्भुतः सनातनतम कपिलः कपीरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डलीचक्री विक्रमयोजितशासनः शब्दातिग शब्दसः शिशिरः शर्वरीकरः अक्रूरः ते
शेषलो दक्षु दक्षिणक्षमिणावरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनीयो धाता पुष्पहासः व्रजागर ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवप्पणः प्रमाणं पाननिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्वरुस्तार सविता प्रपितामहः यज्ञो यज्ञपदे यच्छा यज्ञो यज्ञवाहनः यज्ञभुक्त्यक्तभज्यक्चे यज्ञभुक्त्यक्तशाचर यज्ञं गतज्यज्ञभुक्त्रं नमन्नो दैव च आत्मयो निस्सयं जातो